नारायणीयं दशकं सिक्स्टीन् दक्षोविरिञ्चतनयो मनोस्तनूजां लप्त्वा प्रसूदिमिह षोडशकन्याः धर्मेत्रयोदश ददौ पितृषुस्वदां च स्वाहां हविर्भुजि गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसहं महितानुभावं यज्जन्मनि प्रमुदिताः पुष्पोत्करान् पुष्पोत्करान्पवृषुर्नुनुवः सुरोकाः दैत्यं सहस्रकवचम् कवचैः परीतं साहस्रवत्सरतपस् समरापिलव्यैः पर्यायनिर्मिततपस् समरो भवन्तौ सिष्टैककङ्कटममुम् न्यहतां सलीलम् अन्वाचरन्नुपदिशन् न विमोक्षधर्मम् त्वम् प्रातृमान्पदरिकाश्रममध्यवात्सीः शक्रोतते समतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिकायमारम् कामो बन्धुशाली गान्ता विगसद्विलासैः विद्यन्मुहुर्मुहुरकम्ब मुदीक्ष्य चत्वाम् पीतस्त्वयाद मृदुहासबाजा भीत्यालमङ्गजवसन्त सुराङ्गनावो मन्मानसन्त्विहजुषत् वमिति ब्रुवाणः त्वम् विस्मयेन परितस्तुवदामदैक्षाम् प्रादर्शयस्वपरिचारगकादराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वत्तासिका परिमलैः किल मोहमाभूः तत्ताम् त्वया च जगृहोस्त्रभयैव सर्वसि गर्वशमनीम् पुनरुर्वशीम् ताम् दृष्ट्वोर्वशीम् तव कदाम् च निशम्यशक्रः पर्याकुलो जनिभवन् महिमावमर्शात् एवम् प्रशान्तरमणीय दरावदारात् त्वत्तोऽधिको वरद कृष्ण धनुस्त्वमेव दक्षस्तु तादुरदिलाल नयारजोऽन्तो नात्यातृतस्त्वयि च कष्टम् शान्तिरासीत् येन तनुमेव शर्वं यज्ञे च वैरभिशुने स्वसुदां व्यमानीत् कृत्तेशमर्तिदमगस्सदुकृत्तशीर्षः देवप्रसादिदहरादतलप्तजीवः त्वत्पूरितक्रधुवरः पुनरापशान्तिं स त्वं सत्वं पाहि मरुत्पुरेश सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्दा गोविन्दा